अस्तु, यथा क्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो नमस्काराः। अस्मिन् वर्गे स्वागतम्। अद्य वयं किञ्चित् पूर्वपठितानाम् अंशानां किञ्चित् अवलोकनं कृत्वा अग्रे गच्छामः। अस्तु, गतकक्षायाः एकः गृहपाठः आसीत्। अहम् एकं वाक्यं दत्तवान्, तस्य सप्तमी प्रयोगः कथम् इति प्रश्नः आसीत्। तस्मात् पूर्वम् अहम् इदानीं वाक्यद्वयम् आङ्ग्लभाषायां ददामि। भवन्तः संस्कृते ते वाक्ये कथं वक्तुं शक्नुमः इति कृपया वदन्तु। अस्तु, अहं किञ्चित् बृहतीकरोमि अपि। प्रथमं वाक्यं अत्र सप्तमी प्रयोगः एव। पूर्वं यथा अस्माभिः कृतं तथा एव भविष्यति। इदानीम् अहम् उक्तवान् on Rama going to the forest Dasharatha died. एतद् वयं कथं कृतवन्तः? कोऽपि एतस्य अनुवादं वक्तुं शक्नोति वा? Screen share, please share the screen. ओ अस्तु, तदेव विस्मृतवान्। अस्तु, इदानीं कृपया। रामे वनं गते, अहं वदामि, रामे वनं गते दशरथः दिवं गतः। अस्तु अस्तु, अत्र अस्तु, पृथक् पृथक् वदामः चेत् रामः वनं गतः दशरथः दिवङ्गतः। एवं वाक्यद्वयमस्ति। सप्तम्याः प्रयोगे कृते एतद् वाक्यं भविष्यति रामे वनं गते दशरथः दिवङ्गतः। एवं वाक्यं सिद्ध्यति। एतद् वयं जानीमः, गतकक्षायामपि एतद् दृष्टवन्तः। अत्र किम् इत्युक्ते रामः गतः इति प्रथमाविभक्त्याम् अस्ति। राम प्रश्नः वा? अस्तु, Rama goes to the forest, Dasharatha dies. इति आङ्ग्लभाषायां पृथक् वाक्यं, वाक्यद्वयम्। On Rama going to the forest, on इत्यस्य प्रयोगे सप्तमी विभक्तिः इति वयं जानीमः। इदानीम् आकाशः, स्कै, आकाशे इत्युक्ते इन् द स्कै, तथा तथा on इत्यस्मिन् प्रयोगे सप्तमी विभक्तिः इति वयं जानीमः। कस्य सप्तमी विभक्तिः इत्युक्ते अत्र राम, on Rama इति वदामः, अतः रामे इति भवति। on Rama going to the forest। अत्र यत् प्रथमा विभक्त्याम् अस्ति तस्य सप्तमी विभक्तिः भविष्यति।
रामे वनं गते on Rama going to the forest दशरथः मृतः दिवङ्गतः इति भवति अत्र प्रश्नाः सन्ति वा अस्तु इदानीं अहं द्वितीयम् एकं वाक्यं ददामि भवन्तः कथं अनुवक्तुं शक्नुमः इति भवन्तः वदन्तु वाक्यमस्ति on the teacher asking the question the student answered इति वाक्यमस्ति अस्तु इदानीम् अहम् एकम् अथवा एकां वदामि सः अथवा सा एव कृपया उत्तरं ददातु अस्तु इदानीम् अद्य प्रिया महोदय नमस्काराः भवती अद्य सम्यक् अस्ति वा भवती आं महोदय धन्यवादः उत्तमम् उत्तमम् अस्तु गतकक्षायां वयं सती सप्तमी इत्यस्य पाठं आरब्धवन्तः अत्र वाक्यद्वयम् अस्ति सती सप्तमी प्रयोगे कृते एकेन वाक्येन वक्तुं शक्नुमः इति रामे वनं गते भवती एतद् जानाति वा अवगच्छति वा अहं किञ्चित् जानामि किञ्चित् अस्तु इदानीम् एतस्य प्रयोगं कुर्मः इदानीं भवती कृपया वाक्यद्वयेन वदतु प्रथमं टीचर् आस्क्स् द क्वेश्चन् अस्तु अत्र वयं अस्तु द टीचर् आस्क्ड् द क्वेश्चन् द स्टूडेंट आन्सर्ड इति वाक्यद्वयं कथं संस्कृते वदामः कर्मणि कर्तरिप्रयोगे वा कर्तरि एव प्रयोगः अस्तु अध्यापकः प्रश्नं पृच्छति एकनिमिषम् अध्यापकः प्रश्नं पृच्छति अस्तु छात्रः उत्तरं ददाति अस्तु इदानीं भवती किं करोति कृपया एतस्य भूतकाले वदति वा अस्तु अध्यापकः तवतु रूपं तवतु रूपम् एव अध्यापकः प्रश्नं पृष्टवान् छात्रः उत्तरं दत्तवान् अध्यापकः प्रश्नं पृष्टवान् छात्रः उत्तरं दत्तवान् अस्तु एवं वाक्यद्वयम् इदानीं एतस्य एकेन वाक्येन अध्यापके प्रश्नं पृष्टवते छात्रः उत्तरं दत्तवान् इति सम्यक् वा अस्तु एकः लघुदोषः अस्ति अस्तु अध्यापके प्रश्नं एतस्य सप्तमी विभक्तेः प्रयोगः पृष्टवती पृष्टवती छात्रः उत्तरं दत्तवान् इति अस्तु उत्तमम् एतद् सम्यक् एव अध्यापके प्रश्नं पृष्टवती छात्रः उत्तरं दत्तवान् इति वाक्यम् अत्र पश्यन्तु अध्यापकः पृष्टवान् इति शब्दद्वयं प्रथमाविभक्त्याम् अस्ति तयोः सप्तमी विभक्तेः परिवर्तनं भवति अध्यापकः पृष्टवान् अथवा पृष्टवान् अध्यापकः पृष्टवती अध्यापके इति तयोः सप्तमी विभक्तेः रूपाणि अपेक्षितानि सन्ति अस्तु महोदय एकः प्रश्नः एतत् केवलं भूतकाल सति सप्तमी भूतकालरूपे एव अस्ति वा न तद् अहं वक्ष्यामि
इदानीं अस्तु क्त इति प्रत्ययं दृष्टवन्तः तवतु इति प्रत्ययः अस्ति शत्रु शत्रु शानच् अनयोः प्रत्ययोः पठनमपि वयं कृतवन्तः तदनन्तरं तव्यत् अस्तु अत्र भविष्यत् अत्र शत्रुशानच् केवलं वर्तमानरूपाणि न सन्ति भविष्यत्कालरूपाणि अपि सन्ति तयोः भविष्यति अपि रूपाणि तदनन्तरं तव्यतनीयत् परन्तु केवलं प्रत्ययाः संयोगे एव लकारः संयोगे नास्ति वा नास्ति तद् इदानीं अस्तु वदामि उत्तमः अस्तु प्रश्नः एतेषां सर्वेषां प्रत्ययानां प्रायः इतोपि प्रत्ययाः सन्ति अहं न सम्यक् सम्पूर्णं न जानामि परन्तु एतेषां सर्वेषाम् अपि प्रत्ययानां प्रयोगे सप्तमी सति सप्तमी इति उच्यते एवं रूपं सिद्ध्यति एव सो अत्र तव तु भूतकालं दर्शयतः शत्रुशानच् वर्तमानकालम् अथवा भविष्यत्कालं दर्शयतः तव्यतनीयर् तु कालं न दर्शयतः परन्तु भावं दर्शयतः तद् कथं प्रयोगः इति अग्रे वयं द्रक्ष्यामः परन्तु इदानीं कालम् इत्यस्यैव विषये अवधानं भवतु अस्तु एतेषां सर्वेषां प्रत्ययानाम् उपयोगे सप्तमी रूपाणि सिद्ध्यन्ति एव उपयोक्तुं शक्नुमः अस्तु अत्र अत्र पश्यन्ति चेत् इदानीम् अध्यापकः प्रश्नं पृष्टवान् इति अस्ति अत्र यदि वयम् अस्तु इदानीं एतत् वदामि क्रियाद्वयम् अस्ति अत्र गतः इति एका क्रिया दिवङ्गतः इति अपरा क्रिया अत्र पृष्टवान् इति एका क्रिया दत्तवान् इति अपरा क्रिया इदानीं क्रियाद्वयम् अस्ति सतिसप्तम्याः प्रयोगे कः लाभः इत्युक्ते अथवा कः अर्थः इत्युक्ते एका क्रिया तु ज्ञाता क्रिया अस्ति ज्ञाता क्रिया इत्युक्ते तस्याः कालं वयं जानीमः इदानीं दत्तवान् इति चिन्तयतु तस्याः क्रियायाः कालं वयं जानीमः इत्युक्ते दत्तवान् ह्यः दत्तवान् गतवर्षे दत्तवान् किमपि तस्य कालं वयं जानीमः तस्याः क्रियायाः अपेक्षया इतोपि एकः क्रियः अभवत् इति इत्युक्ते तस्याः क्रियायाः पूर्वम् अथवा अनन्तरम् अथवा तस्मिन्नेव समये इतोपि अपरा क्रिया प्रचलति चेत् तस्याः क्रियायाः सति सप्तमी इति वदामः अथवा सत् सप्तमी प्रयोगं कुर्मः इदानीं ज्ञाता क्रिया अस्ति एषा ज्ञापकक्रिया अस्ति अपरा अस्मिन् वाक्ये तु दत्तवान् इति ज्ञाता अस्तु अस्माकं पुस्तके कथम् उच्यते ज्ञापकक्रिया ज्ञाप्यक्रिया अस्तु ज्ञापकभावः अस्तु ज्ञापकक्रिया ज्ञाप्यक्रिया अस्तु ज्ञातक्रिया अपि सम्यक् एव अहं दृष्टवान् पूर्वं कुत्रापि
ज्ञाप्य इति वयम् इदानीं स्वीकुर्मः। ज्ञाप्यक्रिया, ज्ञाप्या क्रिया अथवा ज्ञाप्यक्रिया, ज्ञापका क्रिया अथवा ज्ञापकक्रिया। अत्र दत्तवान् पृष्टवान्, अत्र ज्ञाप्यक्रिया अस्ति, दत्तवान्। एकनिमिषम्। ज्ञापकक्रिया can be a word ending in the suffixes. अस्तु अस्तु। अत्र पश्यन्तु, ज्ञाप्यक्रिया can be लकाररूपम् अपि। अत्र दत्तवान्, अददात्, अयच्छत् इत्यपि वक्तुं शक्नुमः। तत्र कोऽपि क्लेशः नास्ति, यतः तस्य विभक्ति परिवर्तनं किमपि न भवति। अतः अत्र दत्तवान्, अददात् इत्यपि वयं वक्तुं शक्नुमः। परन्तु ज्ञापकक्रियायाः सप्तमी विभक्तिः आवश्यकी। सप्तमी विभक्तिः तु नामपदानाम् एव अस्ति, न तु क्रियापदानां। क्रियापदानां विभक्तिः इत्येव भावः नास्ति। अतः अददात्, अत्र अपृच्छत् इति वयं वदामः चेत् तस्य सप्तमी विभक्तिः प्रथमा विभक्तिः इति किमपि नास्ति। सो वी कैनॉट कन्वर्ट अपृच्छत् इति सर्वं टु सप्तमी। इफ यू वांट टु यूज सति सप्तमी, तर्हि नामपदस्य एव प्रयोगं क्रियेत, नामपदस्य एव प्रयोगः करणीयः। अतः अत्र क्त प्रत्ययः सः किं नामपदम् एव, तथा एते सर्वे कृदन्तप्रत्ययाः तव तु एते सर्वे एतानि सर्वाणि रूपाणि क्रियापदानि एव। अतः एवं वयम् उपयोक्तुं शक्नुमः। अस्तु, अतः अत्र क्रियाद्वयम् अस्ति। एकस्याः क्रियायाः उपयोगं कृत्वा अन्यायाः क्रियायाः कालं ज्ञातुं शक्नुमः। So we can know that the rough time of the occurrence of this event relates to the occurrence of this event. The timing of the occurrence of these two are in some way related. How they are related, whether first the Jnapaka Kriya occurs or first the Jnapya Kriya occurs, tadu vayam agre drakshyamaha. But roughly they occur at almost the same time. One can occur before the other, अथवा समकालीनत्वम्, अथवा एकस्याः क्रियायाः अनन्तरम् अपरा क्रिया इत्यपि प्रयोगः अस्ति। तत् सर्वं वयम् अग्रे पश्यामः। परन्तु इदानीं मनसि कृपया स्थापयन्तु, क्रियाद्वयम् अस्ति। एका क्रिया अस्ति ज्ञाप्यक्रिया, अपरा क्रिया अस्ति ज्ञापकक्रिया इति। अपि च ज्ञापकक्रियायाः क्रिया नामपदं भवेत्, यतः तस्य सप्तमी परिवर्तनं क्रियते। अपि च एते सर्वे प्रत्ययाः उपयुज्यन्ते इति। अस्तु, एतस्य प्रयोगस्य नाम अस्ति सति सप्तमी अथवा सत् सप्तमी इति। द्वयमपि सम्यक् एव। अत्र विशेषणविशेष्यभावे उपयुज्यते। अत्र समासरूपेण सत्सप्तमी इति उच्यते। अस्तु, किमर्थम् अत्र सति सत् इत्यपि वयम् अग्रे पश्यामः। परन्तु इदानीं रूपाणि नाम एतस्य नाम एवम् इति मनसि स्थापयन्तु, तावत् पर्याप्तम्। अस्तु, इदानीं प्रयोगविषये एकः मुख्यः अंशः। So this is where many people get confused. अतः कृपया सावधानं
शृण्वन्तु। अत्र एषः प्रश्नः अस्ति। On the teacher asking the question, the student answered. अत्र on इति teacher इत्यस्य विषये उच्यते। अतः teacher इत्यस्य एव सप्तमी विभक्तिः भवति। अध्यापके पृष्टवती अस्तु। question teacher द्वयोः question नास्ति, asking teacher teacher asking अध्यापके पृष्टवती। on the teacher asking the student answered. अत्र अन्यासां विभक्तीनां प्रयोगः भवेत्, परन्तु तेषां शब्दानां किमपि परिवर्तनं नास्ति। अध्यापकः प्रश्नं ज्ञानार्थं कक्षायां किमपि कक्षायां किमपि भवतु, इतोपि बहवः शब्दाः सन्ति चेत् तेषां किमपि परिवर्तनं नास्ति। अध्यापकः प्रश्नं ज्ञानार्थं कक्षायां पृष्टवती। अतः अत्र शब्दद्वयस्य एव परिवर्तनं भवति। प्रथमाविभक्त्यां यः अस्ति शब्दः अस्ति तस्य सप्तमी विभक्तिः। इदानीम् अध्यापकः, उत्तमः अध्यापकः। अत्र पश्यन्तु, पृष्टवान् इत्यपि विशेषणमस्ति। अध्यापकः इति शब्दस्य विशेषणम् उत्तमः इत्यपि अस्ति। अतः अत्रापि उत्तमे अध्यापके पृष्टवती प्रश्नं ज्ञानार्थं कक्षायाम् इति सर्वं तथा एव तिष्ठति। अस्तु वा? अत्र इदानीम् अहं मुख्यः अंशः कः इति वदामि। On the teacher asking the question, the student answered. अत्र teacher इत्यस्य सप्तमी विभक्तिः अस्ति। इदानीं किञ्चित् परिवर्तयामि। आङ्ग्लभाषायामेव किञ्चित् अहं परिवर्तयामि। On the question being asked, the student answered. किञ्चित् परिवर्तनं कृतम्। अत्र पश्यन्ति चेत् कर्तरिप्रयोगः on the teacher asking the question इति, अत्र टीचर् अस्ति, क्वेश्चन् इति कर्मपदं तद् द्वितीया विभक्त्याम् अस्ति। परन्तु अत्र on the question being asked इति, the question being asked इति subclause कर्मणि प्रयोगे अस्ति खलु, passive voice। अत्र कः प्रश्नं पृष्टवान् इति न उच्यते। अध्यापकेन भवेत् अथवा केनापि भवेत्, अत्र न दत्तम्। on the question being asked इत्येव अत्र दीयते। इदानीम् एतस्य अनुवादस्य प्रयत्नं कुर्मः। अस्तु, अहं वदामि। परमेश्वरन् महोदय, कृपया वाक्यद्वयेन प्रथमं वाक्यद्वयं वदतु। द क्वेश्चन्, अस्तु अत्र अहम् आङ्ग्लभाषायां लिखामि। अस्तु, अत्र द टीचर् आस्क्ड् द क्वेश्चन्, द स्टूडेण्ट् आन्सर्ड् इति वाक्यद्वयं भवति। अत्र तु वाक्यद्वयम् अस्ति। द क्वेश्चन् वास् आस्क्ड्, द स्टूडेण्ट् आन्सर्ड्। कथम् एतत् संस्कृते वदामः? शिक्षकेन प्रश्नः पृच्छ्यते। शिक्षकेन इति त्यजतु, अत्र शिक्षकः इति नास्ति। टीचर् इति किमपि अत्र नास्ति। तदपि भवेत्, परन्तु इदानीं नास्ति। प्रश्नः पृच्छ्यते इति भूतकालम् आवश्यकं वा? न न न न न प्रश्नः पृच्छ्यते इति तद् पर्याप्तं। परन्तु अत्र लकारस्य प्रयोगः अस्ति चेत् सप्तम्याः प्रयोगः न भवति।
सति सप्तम्याः प्रयोगं वयं कर्तुं न शक्नुमः बिकास् वी केनाट् कन्वर्ट् क्रियापदं टु सप्तमी विभक्ति क्रियापदं डस् नाट् हेव् विभक्ति इट्सेल्फ् अतः अत्र कः प्रत्ययः उपयुज्यते पृष्ठमाना पृष्ठमाने भूतकाले वदतु The question was asked न तु is asked पृष्ठः प्रश्नः पृष्ठः उत्तमं प्रश्नः पृष्ठः पृष्ठः नाम क्त प्रत्ययस्य प्रयोगः उत्तमं प्रश्नः पृष्ठः तदनन्तरं छात्रः उत्तरं दत्तवान् अथवा किम् उत्तरितवान् इत्यपि वक्तुं शक्नुमः उत्तरितवान् किमपि प्रश्नः पृष्टः छात्रः उत्तरितवान् इति इदानीं सति सप्तम्याः प्रयोगे कथम् एतद् वदामः प्रश्ने पृष्ठे छात्रः उत्तरितवान् उत्तमं प्रश्ने पृष्ठे छात्रः उत्तरितवान् अत्र पश्यन्तु प्रश्ने पृष्ठे on the question being asked प्रश्ने पृष्ठे छात्रः उत्तरितवान् उत्तमं धन्यवादः परमेश्वर महोदय सम्यक् अत्र पश्यन्तु प्रथमा विभक्त्यां कर्मपदमेव अस्ति अत्र कर्मणि प्रयोगः इति कर्मणि प्रयोगः इत्यतः प्रश्नः इति कर्मपदमेव परन्तु तस्य प्रथमा विभक्तिः भवति अत्र तु कर्ता एव नास्ति यदि वयं योजयितुम् इच्छामः शिक्षकेन प्रश्नः पृष्टः शिक्षकेन प्रश्ने पृष्टे तथापि वक्तुं शक्नुमः परन्तु अत्र प्रथमा विभक्त्यां कर्मपदमेव अस्ति परन्तु अत्र प्रथमा विभक्त्यां कर्तृपदमेव अस्ति अतः अध्यापके पृष्टवती इति कर्तरिप्रयोगस्य सप्तमी विभक्तिः भवति अत्र तु कर्मणि प्रयोगः तस्य कर्मपदस्य सप्तमी विभक्तिः भवति द्विधा अपि कर्तुं शक्नुमः सति सप्तमी can be applied to anything the karta or the karma depending on how we frame the sentence the teacher asked the question on the teacher asking the question अथवा on the question being asked तथापि वक्तुं शक्नुमः अस्तु इदानीं एतावत् पर्यन्तं स्पष्टं वा अतः यत् अहं वदामि कर्मणि अथवा कर्तरि प्रयोगे सति सप्तमी भवति कर्मणि प्रयोगे अपि भवतु कर्तरि प्रयोगे भवतु यत् यः शब्दः यः अथवा ये शब्दाः प्रथमा विभक्त्यां सन्ति तेषां सप्तमी परिवर्तनं भवति एवं ये शब्दाः प्रथमा विभक्त्यां सन्ति तेषां सप्तमी परिवर्तनं भवति अस्तु अत्र प्रश्नाः सन्ति वा मुख्यः अंशः दिस् इस् दि ओ किमपि अभवत् वा अस्तु
This is the important, one of the most important things about Sati Saptami. It can be Kartari or Karmani or whatever prayoga. ये शब्दाः प्रथमा विभक्त्यां सन्ति तेषां सप्तमी भविष्यति। अस्तु, अत्र इतोपि प्रश्नाः सन्ति वा? तर्हि वयं कांश्चन अभ्यासान् कुर्मः। अस्तु, अहं किञ्चित् चिन्तयामि, इतोपि आम्, इतोपि विषयाः सन्ति। कथम् अत्र एतावन्तः प्रत्ययाः सन्ति, तेषाम् उपयोगे कः अर्थभेदः। इदानीम् अहं शिक्षक अस्तु, प्रश्ने पृष्ठे छात्रः उत्तरितवान्, अथवा प्रश्ने किं पृच्छ्यमाने छात्रः उत्तरितवान्, अथवा अस्तु अत्र अध्यापकः पृष्टवान्, अध्यापकः पृच्छन् अस्ति, अथवा अध्यापकः प्रक्ष्यन् अस्ति। अत्र बहवः प्रत्ययाः, बहूनां प्रत्ययानाम् उपयोगः भवति, तेषाम् अर्थभेदः कः इति तद् अग्रे अहं वदिष्यामि। परन्तु इदानीं अभ्यासं कुर्मः, सतिसप्तम्याः रूपे अभ्यासं कुर्मः। अत्र अभ्यासस्य आरम्भात् पूर्वं रूपाणां विषये किञ्चित् वदामि। भवन्तः जानन्ति तव तु प्रत्ययस्य, इदानीं पठितवान् इति स्वीकुर्मः, तस्य सप्तमी तु पठितवती, पठितवती। एवं अस्तु, त्रिषु वचनेषु अपि भवितुम् अर्हति, त्रिषु लिङ्गेषु त्रिषु वचनेषु। इदानीं अध्यापकेन प्रश्नाः पृष्टाः इति भवन्ति चेत् शिक्षकेन प्रश्नेषु पृष्ठेषु इति भवति, सप्तमी बहुवचनरूपं भवति। अस्तु वा? तव तु एवं तप्रत्ययः पठितः इति चिन्तयतु, तस्य सप्तमी तु पठिते, सुलभमेव तद्। अत्र किं स्त्रीलिङ्गे पठितवान् पठितवती, क्षम्यतां, पठितवान् पठितवती, अत्र पठितवती इति पुल्लिङ्गे सप्तमी, स्त्रीलिङ्गे सप्तमी रूपं किम्? पठितवत्या, पठितवत्यां, पठितवत्याम् इति सप्तमी। आम् आम्, तथा एव नपुंसकलिङ्गे अपि अस्ति। इदानीं एतस्य प्रयोगः बहु विरलः। पठितवत् इति एकं रूपम् अस्ति नपुंसके, तस्यापि सप्तमी विभक्तिः बहुवचनरूपं पठितवत्सु। उत्तमं, पठितवत्सु। अस्तु, पठितवतीषु। उत्तमं, पठितवन्तः पठितवन्तः पठितवत्यः अपि च पठितवन्ती इति एतेषां सप्तमी विभक्तिरूपाणि सन्ति। पठितवत्सु, पठितवत्सु, पठितवतीषु, पठितवतीषु अपि च पठितवत्सु। एवं द्विवचनस्य रूपाणि अपि सन्ति, परन्तु विरलः प्रयोगः, अतः चिन्ता मास्तु। क्त पठितः पठिता, अस्तु, पठिता पठितं पठितं, तेषां पठिते पठितायाम् इति किल, पठितायां, पठिता इत्यस्य पठितायाम् अपि च पुनः पठिते, एवं रूपाणि सन्ति। बहुवचने अपि पठितेषु, पठितासु, पठितेषु इति। एवम्। अस्तु, इदानीं शत्रु
शत्रुप्रत्ययस्य रूपाणि कथं भवन्ति? गच्छन् पठन् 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 पठति गच्छन् पठति पठन्ति पठति पठन् पठन्ति पठन्ति अपि च पठत् पठत् अस्तु पठति एतेष न पठन्ति पठति पठन्ति पठति पठति पठन्ति पठति पठति पठन्त्यां पठन्ति पठन्त्यां पठत् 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 पठन्त्यां पठन्त्यां पुनः पठति पठति एवं त्रिषु लिङ्गेषु रूपाणि सन्ति तस्य बहुवचनरूपाणि अपि इदानीं पठन्तः इति पठन्तः पठन्त्यः अपि च पठन्ति पठतः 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 पठन् अस्तु पठतः पठत्सु पठत्सु पठत् अस्तु च पठतिषु एवं वा पठन्तिषु पठन्तिषु पुनः पठत्सु एवं नदीषु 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 समानः अस्ति वा नदीषु नदी शब्दवत् नदी ईकारात् पठतीषु आम् आम् अत्र पठन्ति इति ईकारः ईकारान्तः ईकारान्त स्त्रीलिङ्ग पठतीषु एवं शत्र शानच् पुनः सुलभमेव शानच् शानच् रूपाणि अस्तु पठमानः इति नास्ति पट् इति किं अस्ति आम् परन्तु इदानीं पच् इति स्वीकुर्मः पचमानः उभयपदी अस्ति पचमानः पचमाना पचमाना पचमानं पचमानम् इति त्रिषु लिङ्गेषु सन्ति तेषां सप्तमी रूपाणि सन्ति पचमाने सुलभमेव अकारान्तः अथवा आकारान्तः शब्दाः पचमानायां पचमानायाम् अपि च पचमाने एवं रूपाणि सन्ति पुनः बहुवचने पचमानेषु पचमानासु पचमानेषु इति रूपाणि पुस्तके पठ्यमाने इति दत्तं न न न न तद् कर्मणि शानच् तद् वयं पूर्वं न पठितवन्तः इदानीम् अहं तदपि वदामि परन्तु क्लेशः मास्तु अहं तदपि वदामि वक्ष्यामि अग्रे इदानीं कांश्चन सुलभान् अभ्यासान् वयं कुर्मः गृहपाठं अस्ति गृहपाठम् अस्ति तद् अनन्तरं कुर्मः अभ्यासानाम् अनन्तरं वयं कुर्मः गृहपाठम् अस्तु गृहपाठस्य चर्चा इदानीम् अहम् एकम् अथवा एकां पृच्छामि सः अथवा सा एव कृपया वदतु अस्तु अत्र सत् इत्यस्य विषयमपि वदामि सत् अत्र शत्रुप्रत्ययस्य रूपाणि कथं भवन्ति इति वयं जानीमः पट् इत्युक्ते पठन् परन्तु अस् धातुः अस्ति अस् इति धातुः अस्ति तस्य शत्रन्तं रूपं किम् सन् सन् उत्तमं सन् अथवा स्त्रीलिङ्गे सन्ति सति इति नपुंसके सत् ओ सन्ति वा
सन्ति वा सति वा अस्तु सन्ति इति सम्यक् इति चिन्तयामि वयं पश्यामः अस्तु अत्र अभ्यासे वयं द्रष्टुं शक्नुमः सति एव इति चिन्तयामि सति इत्येव चिन्तयामि एतेषां सप्तमी विभक्तिरूपाणि सन्ति सति सत्यां सति इति अत्र पश्यन्तु आङ्ग्लभाषायामपि एवं स्थूलतया चिन्तयितुं शक्नुमः प्रश्ने पृष्टे on the question asked परन्तु अत्र किमपि being इति अस्ति तद् वयं सति इति वक्तुं शक्नुमः संस्कृते इति स्थूलतया चिन्तयतु एक्साक्ट् इक्वलेन्स् इति नास्ति परन्तु प्रश्ने पृष्टे सति on the question being asked इति रूपम् अस्ति अत्र सति इति ऑप्शनल अत्र विकल्पेन एव वदामः यदि वक्तुम् इच्छामः वक्तुं शक्नुमः यदि वक्तुं न इच्छामः वक्तुं न अपेक्षते अतः प्रश्ने पृष्टे अपि सम्यक् प्रश्ने पृष्टे सति अपि सम्यक् एवम् अतः एव तस्य प्रयोगः सति सप्तमी इति उच्यते अथवा सत् सप्तमी इति I have one question. The Sati Saptami is Sati is the Visheshanam of Saptami, the word Saptami. No, Saptami is in Strilingam, Sati is in Pullingam. Oh, तर्हि अस्तु अस्तु उत्तमः प्रश्नः अस्तु तत् किञ्चित् अहं दृष्ट्वा एव वदामि इदानीं कथम् इति न जानामि अत्र उक्तवान् सति सप्तमी इति विशेषणविशेषभावः प्रायः नास्ति बट् इकारान्त पुल्लिङ्ग अपि स्त्रीलिङ्ग अपि अस्ति किल इकारान्त पुल्लिङ्ग स्त्रीलिङ्ग अपि अस्ति इकारान्त स्त्रीलिङ्गः शब्दः अस्ति परन्तु सप्तमी इति स्त्रीलिङ्गः शब्दः अतः सति यदि एषः विशेषणविशेषभावः अस्ति तर्हि सति इत्यस्य पदस्य अपि सप्तमी स्त्रीलिङ्गरूपमेव भवति but this is not the स्त्रीलिङ्ग एतत् विशेषणभावः नास्ति किमर्थं चेत् सति इति पदं सप्तमी विभक्त्याम् एव अस्ति सप्तमी इति पदम् प्रथमा विभक्त्या अस्ति ततः एतत् विशेषणभावः नास्ति भावः नास्ति इति आं सम्यक् प्रायः अत्र सति इति सप्तमी रूपं किमपि इति सति सप्तमी इति किमपि अस्ति अहं कथम् एषः प्रयोगः उत्पन्नः इति न जानामि परन्तु उत्तमः प्रश्नः Okay. And one more question. If I'm using Shatra anyways or Shanach anyways, then why use Sati Saptami? Because anyways it is going to show Samakalikatvam or minor difference in time only. उत्तमः प्रश्नः अत्र इतोपि एकः अंशः अस्ति किम् अत्र अहम् उक्तवान् समानकर्तृकत्वं this is the reason for in fact if it is the same doer then it is enough to use Shatra or Shanach alone is enough. You can use Shatra Shanach Tavatu Tesham. Same use of Sati Saptami will not occur at all. Sati Saptami will occur only if the subject is different in both the classes. Astu. Atra astu yadi samanakartrikatvam asti tarhi kim tarhi anyani anyesham kridantanam प्रयोगः
पर्याप्तः इदानीम् उदाहरणार्थं त्वा यत् अथवा तव तु अस्तु शत्रे शानच् एतेषां केवलं प्रयोगः पर्याप्तः एतेषां केवलः प्रयोगः पर्याप्तः परन्तु यदि समानकर्तृकत्वं नास्ति तर्हि सतिसप्तम्याः प्रयोगः एव कर्तुं सतिसप्तम्याः प्रयोगमेव कर्तुं शक्नुमः इदानीं वयम् एकम् उदाहरणं वक्ष्यामः सः अस्तु बालकः खादति बालकः दूरदर्शनं पश्यति अत्र समानकर्तृकत्वम् अस्ति इति कारणात् बालकः खादन् दूरदर्शनं पश्यति एवं वक्तुं शक्नुमः परन्तु इदानीं किं पिता खादति बालकः दूरदर्शनं पश्यति एतस्य वाक्यद्वयस्य प्रयोगे यदि वयम् एकेन वाक्येन वक्तुम् इच्छामः तर्हि सतिसप्तमी एव उपयोगः करणीयः इदानीं पितरि खादति खादन् खादति इति सतिसप्तम्याः प्रयोगः शत्रु खादन् इत्यस्य सप्तमी खादति अत्र क्रियापदं नास्ति खादति इति क्रियापदं नास्ति परन्तु सप्तमी विभक्तिरूपं खादन् इत्यस्य पितरि खादति सति सति इति विकल्पेन आगच्छति बालकः दूरदर्शनं पश्यति एवम् अवगतः वा Avagatam. One more question. In English, we are translating it as on the father eating, the boy is seeing the TV. But this can also be translated to while the father is eating, the boy is also seeing. Correct? Satyam. So for while or on, I can use both. I can use Sati. When also you can use. When the father came. But when will be yada kada no? Yada kada Sati Saptami can be changed. Can be used. Okay. Thank you. उत्तमः प्रश्नः अस्तु महोदय सत् सप्तमी अहं चिन्तयामि किञ्चित् एतत् समास इति अस्ति तथैव सत् सप्तमी इति एकपदमेव अहं चिन्तयामि सत्यं सत्यं परन्तु अस्तु अत्र नामद्वयम् अस्ति सति सप्तमी अथवा सत् सप्तमी अत्र सति सप्तमी इति चेत् अस्तु अस्माकं पुस्तके पश्यामः अस्तु तस्य नाम तु न दत्तम् अस्तु प्रायः वयं अत्र सति सप्तमी इत्येव उच्यते एतस्य कथम् उत्पादः अस्ति इति अहं न जानामि I don't know what kind of samasa this is नामद्वयम् अस्ति सप्तमी अपि अस्ति सति सप्तमी इत्यपि अस्ति तदैव षट् सप्तमी अपि अस्ति तत्र षट्
तत्र षट् सप्तमी एव अस्तु वदन्ति किल? न वस्तुतः तद् सतः षष्ठी इति उच्यते सतः षष्ठी इति इतोपि एकं रूपम् अस्ति it conveys a slightly different meaning परन्तु तस्यापि प्रयोगः प्रायः एतस्य अर्थे एव अस्ति इदानीं पितुः खादतः सतः बालकः दूरदर्शनं पश्यति तथापि वक्तुं शक्नुमः परन्तु अर्थभेदः अस्ति there is a difference एकनिमिषं किमपि अभवत् परन्तु सतषष्ठी सति सप्तमी इत्यनयोः भेदः अस्ति अतः वयम् इदानीं सति सप्तमी इत्यस्य एव पठनं कुर्मः न तु सतषष्ठी it has a slightly different meaning अस्तु वा What I mentioned was Shat Saptami. There is also that usage. Shat Saptami. Ramasya Vanam Gate, Dasharataha Divam Gataha. There is that type of a usage is also there where they call it Shat Saptami. I mean, that is what my understanding is. अस्तु अस्तु प्रायः अहं तत् न जानामि but I thought that usage is called satah shashti not shat saptami यतः तदेव अहम् उक्तवान् अत्र बालकः अस्तु अत्र शिक्षक अध्यापके प्रश्नं पृष्टवती छात्रः उत्तरं दत्तवान् अध्यापकस्य प्रश्नं पृष्टवतः छात्रः उत्तरं दत्तवान् तथापि वक्तुं शक्नुमः षष्ठी विभक्तेः प्रयोगः परन्तु भिन्नः अर्थः इट हैज अ डिफरेंट मीनिंग अतः इदानीं तस्य चर्चा मास्तु वयं सतिसप्तम्याः एव चर्चां कुर्मः प्रायः अनन्तरं वयं तत् पठामः अस्तु परन्तु उत्तमः प्रश्नः हेमा महोदय इदानीम् इतोपि प्रश्नाः सन्ति वा अथवा वयम् अभ्यासं प्रविशामः पुस्तके सप्तमी इति दत्तं कुत्र कुत्र अस्ति आरम्भे कृतन्ताः इति खलु सप्तमी इति अस्तु परन्तु पश्यन्तु अत्र अत्र तु इतोपि एकः पुस्तकः एकस्मिन् पुस्तके अत्र सती सप्तमी इति दत्तमस्ति अतः रूपद्वयमपि प्रयुज्यते अस्तु इदानीम् अहम् एकम् अथवा एकां वदामि सः अथवा सा एव कृपया उत्तरं ददातु अस्तु प्रथमम् अस्ति वेङ्कटरामन् महोदय भवान् कृपया वाक्यद्वयं पठतु तदनन्तरं पृथक् पृथक् वाक्यद्वयस्य उपयोगेन पुनः वाक्यं वदतु म्यूट् भवान् ध्वनिमुखे अस्ति सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः the sun set we returned home सूर्यः अस्तं गतः वयं गृहम् प्रत्यागताः उत्तमम् उत्तमं तदेव सूर्यः तावत् पर्याप्तं धन्यवादः महोदय सूर्यः अस्तं गतः सूर्यः अस्तं गतः अस्ति किमपि
वयं गृहं प्रत्यागताः इति वाक्यद्वयम् अस्ति। उत्तमं, धन्यवादः। इदानीं अनुराधा महोदय, भवती द्वितीयं वाक्यं कृपया पठतु। शिक्षके आगते सति छात्राः तूष्णीम् अभवन्। When the teacher came, the students fell silent. शिक्षकः आगतः छात्राः तूष्णीम् अभवन्। उत्तमं। शिक्षकः आगतः छात्राः तूष्णीम् अभवन्। उत्तमं, धन्यवादः। अग्रे हेमा महोदय, भवती कृपया वदतु। श्रीरामं वनं गते सति दशरथः प्राणान् अत्यजत्. When Rama went away to the forest, Dasharatha died. श्रीरामः वनं गतः दशरथः प्राणान् अत्यजत्. उत्तमं। श्रीरामः वनं गतः दशरथः प्राणान् अत्यजत्। उत्तमम्। अस्तु, अग्रे सूर्या महोदय, भवती कृपया पठतु। कौसल्यायाम् आगतायां सत्यां सीता उत्थितवती. When Kausalya came, Sita stood up. Kausalya agata, Sita uttitavati. उत्तमं। कौसल्या आगता सीता उत्थितवती। उत्तमम्। अस्तु, इदानीं राम महोदय, नमस्कारः। भवान् अस्ति वा? अस्ति महोदय, अस्ति महोदय। अस्तु, भवान् अवगच्छति वा सतीसप्तम्याः विषयं? आं, शृण्वन् आसं महोदय, अतः अहं प्रयत्नं करोमि। कृपया पञ्चमस्य वाक्यस्य छेदनं करोतु। त्वयि आगते अहं गृहे न आसम्. When you came, I wasn't there at the house. त्वम् आगतः अहं गृहे न आसम्. उत्तमं। त्वम् आगतः त्वम् आगतः अहं गृहे न आसम्. उत्तमम्। अहं गृहे न आसम्। उत्तमं, धन्यवादः। इदानीं शारदा महोदय, भवत्याः क्रमः। घण्टायां वादितायां सर्वे छात्राः गतवन्तः। घण्टा वादिता सर्वे छात्राः गतवन्तः। उत्तमं। घण्टा अस्तु, घण्टा वादिता सर्वे छात्राः गतवन्तः। उत्तमं, धन्यवादः। इदानीं सूर्या महोदय, भवती अग्रिमं करोतु कृपया। समये प्राप्ते सति सर्वे छात्राः गतवन्तः. समयः प्राप्तः, सर्वे छात्राः गतवन्तः. उत्तमम्, उत्तमं, धन्यवादः। इदानीं प्रिया महोदय, भवती करोति वा? महोदय। वसन्तकाले सम्प्राप्ते सति कोकिलः कूजति। वसन्तकालः सम्प्राप्तः कोकिलः कूजति। उत्तमम्। अस्तु, इदानीं परमेश्वरन् महोदय, भवान् कृपया नवमं वाक्यं करोतु। पुत्रेषु परीक्षायाम् उत्तीर्णेषु माता सन्तुष्टा. पुत्राः परीक्षायाम् उत्तीर्णाः, माता सन्तुष्टा। उत्तमम्। अस्तु, पुनः वेङ्कटरामन् महोदय, भवान् अग्रिमं कृपया करोतु। दशमं वाक्यं ध्वनिमुखे अस्ति भवान्। अस्मासु आगतेषु सत्सु किमर्थं भवन्तः तूष्णीं स्थितवन्तः इति प्रश्नः। अस्मासु अस्मान्
वयं वयं आगताः किमर्थं भवन्तः तूष्णीं स्थितवन्तः? उत्तमं। वयम् आगताः तदा किमर्थं भवन्तः तूष्णीं स्थितवन्तः इति प्रश्नः। उत्तमं, धन्यवादः। अग्रिमं हेमा महोदय, भवती कृपया करोतु। न श्रूयते किमपि। धनिकेन धने दीयमाने सति दीयमान दीयमाने दीयमाने तत्र उट्टङ्कनदोषः। दीयमाने सति भिक्षुकाः आगताः। When the rich man gave money, the beggars came. So, dhanikena dhanam diyamanam भिक्षुकाः आगताः। धनिकेन धनं दीयमानं भिक्षुकाः आगताः। अत्र शानच् प्रत्ययस्य कर्मणि रूपम् उपयुज्यते। क्षम्यतां, अत्र वाक्यद्वयम् आवश्यकं खलु? सो धनिकेन धनं दीयते। धनिकेन धनं दीयमानम् अस्ति। वाक्यद्वयम् आवश्यकं चेत् धनिकेन धनं दीयते इति वक्तुं शक्नुमः वा? इति वक्तुं शक्नुमः, निश्चयेन समानः अर्थः एव, परन्तु दीयते इति क्रियापदं लकाररूपम् अस्ति। परन्तु अत्र लकाररूपस्य प्रयोगः मास्तु ज्ञापकक्रियायाः इति वयं दृष्टवन्तः। अतः लिटरल ट्रांसलेशन इज धनं दीयमानम् अस्ति इति विभजनं कर्तुं शक्नुमः। परन्तु यत् भवान् वदति तत् सत्यमेव। दीयते इत्येव अर्थः। धनिकेन धनं दीयते, अत्र कर्मणि प्रयोगः। कर्मणि शानच् दत्तं धनं दत्तम् इति भूतकालं दर्शयति। परन्तु अत्र दीयमानम् इत्युक्ते इस् गिविङ्ग्, वर्तमानकालं दर्शयति, तदेव। परन्तु आम्, दत्तं दीयमानं कालभेदः एव अस्ति, परन्तु अर्थः समानः। अस्तु, धनिकेन धनं दीयते अथवा दीयमानम् अस्ति, भिक्षुकाः आगताः इति। अस्तु, कर्मे शानच् इत्यस्य प्रयोगम् अहम् अग्रे वक्ष्यामि, चिन्ता मास्तु। इदानीम् अग्रिमं वाक्यम् अनुराधा महोदय, भवती कृपया करोतु। सर्वेषु शयानेषु सत्सु चोरः गृहं प्रविष्टवान्। While everyone was sleeping, the thief came into the house. Sarveshu shayaneshu satsu. What's the prathama vibhakti? Shayaneshu shayanam shayane shayanani. परन्तु सर्वाणि पुल्लिङ्गे सर्वेषु शयानेषु शयानाः, करेक्ट्? सर्वाः शयानाः चोरः गृहं प्रविष्टवान्। सर्वे शयानाः, सर्वे शयानाः चोरः गृहं प्रविष्टवान्। उत्तमं। सर्वे शयानाः आसन् अथवा सन्ति, तस्मिन् समये चोरः गृहं प्रविष्टवान् इति। अस्तु, उत्तमं। सर्वे शानच्, अत्र शेते इति रूपं।
तस्य शयानः इति शानच् प्रत्ययान्तं रूपम् उत्तमं धन्यवादः शारदा महोदय भवती कृपया अग्रिमं 13 वाक्यं भक्तैः ध्याने क्रियमाणे वार्तालापं मा कुरु भक्ताः ध्यानं कुर्वन्ति वार्तालापं मा कुरु इस् इट् करेक्ट् सत्यं परन्तु अत्र क्रियमाणे इत्यस्य प्रथमाविभक्तिरूपं क्रियमाणः भक्ताः ध्यानं क्रियमाणाः न तथा नास्ति ध्यानं क्रियमाणं क्रियमाणं सत्यं भक्तैः ध्यानं क्रियमाणम् अस्ति वार्तालापं भक्तैः ध्यानं क्रियमाणम् अस्ति वार्तालापं मा कुरु so we have to use only shatru or shanach यतः अत्र शत्रु शानच् यत्किमपि प्रयुज्यते तस्य एव परिवर्तनं प्रथमाविभक्ति परिवर्तनं वयं कुर्मः ओके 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 अस्तु प्रिया महोदय भवती अग्रिमं कृपया करोतु अस्तु महोदय राहुणा चन्द्रे ग्रस्यमान सति भोजनम् आम् चन्द्रे ग्रस्यमाने सति भोजनं न करणीयम् अत्र राहुणा चन्द्रः ग्रस्यमानः अस्ति भोजनं न करणीयम् इति उत्तमम् अत्र किं when the moon is eclipsed अस्तु चन्द्रः ग्रस्यमानः भोजनं न करणीयम् उत्तमं धन्यवादः one question into this thing that diyamanah grasyamanah must be some reason for them to have done like that. Is there any reason for that? No, it is a mistake only. मुद्रण दोषः it is a mistake. Okay. अस्तु इदानीं सूर्या महोदय भवती अग्रिमं कृपया करोतु तया गीतं गीयमानं सर्वाः तृप्तिम् अनुभूतवत्यः तया गीतं गीयमानम् अस्ति सर्वाः तृप्तिम् अनुभूतवत्यः उत्तमं धन्यवादः इदानीं राम महोदय भवान् कर्तुं शक्नोति वा आं महोदय बालिकायाम् आगतवत्यां सत्यां जनाः करताडनं कृतवन्तः बालिका आगतवती अस्ति जनाः करताडनं कृतवन्तः उत्तमं बालिकायां क्षम्यतां बालिका आगतवती जनाः करताडनं कृतवन्तः उत्तमम् अत्र आङ्ग्लभाषायाम् एवं वदामः ऑन द गर्ल कमिंग द पीपल क्लैप्ड इति क्लैप्ड उत्तमम् अस्तु परमेश्वरन् महोदय भवान् अग्रिमं करोतु कृपया वृक्षे पतितवती सति वाहनानि स्थगितानि वृक्षः पतितवत् इति वृक्षः तु पुल्लिङ्गे एव पतितवान् वृक्षः पतितवान् वाहनानि स्थगितानि उत्तमम् अत्र पश्यन्तु वाक्यद्वयम् अस्ति परन्तु तयोः कारणकार्य किमपि भावः भवेत् इति नास्ति there need not be any cause and effect between the two things they are just occurrences related by time तावदेव एकं कार्यम् अभवत् तस्य कारणात् एव अपरं कार्यम् अभवत् इति किमपि नास्ति they can be two totally unrelated things काकताळीयम् अपि स्यात् परन्तु
related by time, तदेव सति सप्तम्याः प्रयोगे सूच्यते. अस्तु, उत्तमं. हेमा महोदय, भवती करोति वा? महोदय, वृक्षे वृक्षः पतितः अपि वक्तुं शक्नोति वा? तदपि सम्यक् एव, परन्तु प्रत्ययस्य प्रयोगः तत्र वृक्षे पतिते वाहनानि स्थगितानि इति अस्ति चेत् वृक्षः पतितः इति वक्तुं शक्नुमः, परन्तु अत्र वृक्षे पतितवती इति पततु प्रत्ययः. So it should be vrikshah patan asti, is it? न वृक्षः पतितः प्रत्ययस्य प्रयोगः. Ta pratyaya. Okay. पतितः. अत्र तु तव तु प्रत्ययस्य प्रयोगः पतितवती इति, पतितवान्. यदि भवती अत्र प्रत्ययस्य प्रयोगं कर्तुम् इच्छति तर्हि वृक्षः पतत् अस्ति, पतत् अस्ति, पतत् अथवा पतन् अस्ति वा? अस्तु, पतन् अस्ति, वाहनानि स्थगितानि. अस्तु, परन्तु तस्य सति सप्तमी रूपं भवति वृक्षे पतति वाहनानि स्थगितानि. वृक्षे पतति सति वाहनानि स्थगितानि, एवं भवति शत्रुप्रत्ययस्य सप्तमी रूपम्. अस्तु शारदाम्, अस्तु इदानीं वेङ्कटरामन् महोदय, भवान् 11, अस्तु 18 भवत्याः प्रश्नः वा? गुरौ आहूतवती सति शिष्याः आगतवन्तः. When the teacher called, the students came. Guruः आहूतवान् अस्ति, शिष्याः आगतवन्तः. उत्तमं. गुरुः आहूतवान्, शिष्याः आगतवन्तः इति वाक्यद्वयम् अस्ति. उत्तमम्. इदानीं अस्तु शारदा महोदय, भवती एव 19तमं वाक्यं करोति. पितामह्यां धान्यं स्थापितवत्यां पक्षिणः समागतः. पितामही धान्यं स्थापितवती, पक्षिणः समागताः. On the grandmother placing grains, the birds came. उत्तमं, धन्यवादः. सूर्या महोदय, भवती समापयतु कृपया. सूचनां दत्तवती राज्ञी, सैनिकः धावितवन्तः. राज्ञः सूचनां दत्तवती, सैनिकः धावितवन्तः. किञ्चित् दत्तवती ईकारान्त प्रथमा विभक्ति. न दीर्घ ईकार. राज्ञी इति कीदृशः शब्दः? तस्य प्रथमा विभक्ति रूपं किम्? राजन् शब्दः नकारान्त शब्दः. प्रथमा रूपं राजा. उत्तमं. तर्हि किमर्थं दत्तवान्? राजा सूचनां दत्तवान्, सैनिकः धावितवन्तः. उत्तमं. क्षम्यतां महोदय. उत्तमं. राजा सूचनां दत्तवान्, सैनिकाः धावितवन्तः इति. उत्तमम्. एवम्. अत्र तु अस्तु, किम् अत्र उच्यते? You know that in the locative absolute construction. Astu, atra in linguistics, this is called absolutive iti. Locative absolutive. Atra absolute iti uchyate, paranta absolutive. Two verbs have nyapya nyapaka
bhavah, that is the former verb indicates the latter. Astu astu. Surye astam gate vayam griham pratyagata. Here gate is kta pratyayanta form. Diyamane is karmani shanach. Agata vatyam is tavatu pratyayanta form. Astu. As you have observed earlier, the locative absolute can be used in all three numbers, singular, plural, astu tadvayam drishtavantah. Jnapaka kriya can be a word ending in kta, shanach, karmani, astu. Karmani or kartari dvayamapi. Tavatu, etc. Besides shatru and shanach. Atre etc. ityasmin tavya taniyar api asti. Itopi pratyaha prayaha santi. Aham samyak na janami. ज्ञापक क्रिया इन शत्रु याने गच्छ अस्तु इतोपि किम अभ्यासाः सन्ति वयम् अग्रिमे वर्गे कुर्मः इदानीम् अहम् एकं वक्तुम् इच्छामि अत्र प्रथमं गृहपाठः आसीत् गृहपाठस्य विषये वयं चर्चां कुर्मः गृहपाठः कः इत्युक्ते अत्र अहम् एकं वाक्यं दत्तवान् न कूपखननं युक्तं प्रदीपे वह्निना गृहे इति दिस् इस् अ सेयिङ्ग् सुभाषितम् इति चिन्तयन्तु अत्र अथवा सूक्तिः इति चिन्तयन्तु अन्वयं कृत्वा वह्निना गृहे प्रदीप्ते कूपखननं न युक्तम् इति इदानीम् अस्तु अहम् एकम् अथवा एकां वदामि सः अथवा सा एव कृपया प्रयत्नं करोतु यः गृहपाठं न कृतवान् अथवा कृतवती सः अथवा सा एव कृपया वदतु इदानीम् अस्तु राम महोदय भवान् अस्ति वा न श्रूयते किमपि अस्तु प्रायः सः योजितः नास्ति अस्तु इदानीं प्रिया महोदय भवती अत्र पश्यतु सति सप्तम्याः प्रयोगः कुत्र अपि च पृथक् पृथक् वाक्येन वदामः चेत् कथं वदामः इति कृपया अस्तु अहं प्रयत्नं करोमि गृहे प्रदीप्ते इति सति सप्तम्याः प्रयोगः अस्ति वह्निना गृहं प्रदीप्तं कूपखननं न युक्तम् इति अहं चिन्तयामि उत्तमम् अस्तु वाक्यस्य कः अर्थः अस्तु वाक्यद्वयस्य कः अर्थः एतत् सुभाषितम् अहं श्रुतवती यत् समये गृहे एव वह्निना प्रयुक्तः अस्ति तत् समये कूपस्य खननं कृत्वा लाभः नास्ति इति उत्तमम् उत्तमम् वह्निः इत्युक्ते अग्निः अग्निना गृहं प्रज्वालयति इति चिन्तयन्तु the house is on fire iti tasmin samaye koopakananam na yuktam at that time digging a well is not the right activity to do well should have been dug before and you should have the water to put out the fire at that time iti paryapta tatparyam iti chintayami annina grihe pradipte koopakananam na yuktam iti इदानीं वयम् इतोपि किं सतिसप्तम्याः प्रयोगं पश्यामः अत्र भज गोविन्दम् इति प्रायः भवन्तः सर्वे जानन्ति बहु प्रसिद्धः एषः आदिशङ्कराचार्यैः रचितं श्लोकम् अस्ति रचितः श्लोकः इदानीम् अहं पृच्छामि कोऽपि सः अथवा सा एव कृपया पठतु अस्तु सूर्या महोदय भवती अत्र भज गोविन्दम् इति
इत्यस्य प्रथमस्य भागस्य श्लोकस्य पठनं करोतु। भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति डुक्रुङ्करणे उत्तमम्। अत्र सति सप्तमी प्रयोगः सम्प्राप्ते सन्निहिते काले। उत्तमं। तर्हि वाक्यद्वयेन विभजनं करोतु कृपया। सम्प्राप्ते सन्निहिते काले नहि रक्षति काले द्वितीयवाक्यमेव वा महोदय? प्रथमं न। प्रथमे वाक्ये तु सति सप्तम्याः प्रयोगः नास्ति। सम्प्राप्तः सन्निहितकालः डुक्रुङ्करणे न रक्षति। उत्तमम् उत्तमम्। अत्र डुक्रिन्करणे इति कर्ता अस्ति अत्र। इट् इस् द डूअर्। डुक्रिन्करणे इति एकं सूत्रं तत्र किं धातुपाठे एकं सूत्रम् अस्ति। डुक्रिन्करणे न रक्षति। कदा न रक्षति? सम्प्राप्तः सन्निहितः कालः यदा अस्ति तदा डुक्रिन्करणे न रक्षति। इत्युक्ते सन्निहितः कालः सम्प्राप्तः अस्ति। सन्निहितः कालः द एंडिंग कालः सम्प्राप्तः इस् रीच्ड। इत्युक्ते when you are about to die इति। सन्निहितः कालः सम्प्राप्तः यदा तदा डुक्रिन्करणे न रक्षति इति तात्पर्यम्। सुलभमेव किल? सर्वे अवगच्छन्ति वा? ऑन द टाइम ऑफ डेथ बीइंग रीच्ड डुक्रिन्करणे न रक्षति। The grammar rules will not save you, will not protect you. So we need not study. जनाः वदन्ति। अस्तु। डुक्रिन्करणे is in सप्तमी। डुक्रिन्करणे is in सप्तमी, परन्तु तत् सति सप्तमी इति नास्ति। इट् इस् जस्ट् व्याकरणसूत्रम्। अत्र अहं दर्शयामि। इति अष्टाध्यायी.com अत्र धातुपाठः इति अस्ति किल? तत्र गत्वा पश्यामः चेत् भूः सत्तायां येद् वृद्धौ इति सूत्राणि सन्ति। वाट् दिस् मीन्स् इस् भू सत्तायां। सत्तायाम् इत्युक्ते तस्य अर्थः कः? So the dhatu pata gives the root along with its topical meaning and typical meaning. Sattayam ityukte existence. अत्र सत्तायाम् इत्यस्य सप्तमी प्रयोगः अस्ति। It is saying bhu is used in the sense of satta. Ed is used in the sense of vriddhihi iti. तत्र तथा अर्थः, परन्तु सति सप्तम्याः कोऽपि सम्बन्धः नास्ति। It is simply saptami, but different reason. Astu. Idanim agre gachamah. Kutra asti? Evam. Etadapi astu. Etadapi. क्षेमा महोदय भवती कृपया एतत् पठतु। यावत् भवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये। अस्तु, इदानीं द्वितीयं भागम् एव वयं पुनः
पठामः कृपया एकवारं पठतु गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये वायौ गतवती वायुः गतवान् भार्या बिभ्यति तस्मिन् काये उत्तमं वायुः गतवान् देहापाये वायुः गतवान् the wind exited out of the body इति किमपि अथवा when the life has gone out when the life is in the प्राणः जातः आम् सत्यम् अहम् इदानीं चिन्तयामि अत्र देहापाये इति अस्ति तदपि सति सप्तम्याः प्रयोगः अस्ति वा नास्ति वा but the previous also I think is sati saptami yavat pavano nivasati dehe nivasan dehe nivasan pavanah dehe nivasan tavat pruchati kushalam gehe that is also sati saptami that is latlakara I feel आम् no लट्लकार प्रयोगः आम् यावत् देहे पवनः निवसति तावदेव देहे अत्र सप्तमी एव परन्तु सति सप्तमी नास्ति देहे इन् द बॉडी as long as वायुः पवनः इत्युक्ते वायुः resides in the body तावत् कुशलं पृच्छति गेहे गेहे इत्युक्ते गृहे तावत् जनाः गृहजनाः कुशलं पृच्छति they inquire after your well-being. I have a feeling that also could be sati saptami nivasan asti न व्याकरणदृष्ट्या तथा वक्तुं शक्नुमः एव परन्तु अर्थः तु न सिद्धः it does not make sense पवनः इत्येव प्रथमविभक्त्याम् अत्र अस्ति पवनः देहः निवसन् इति सर्वे प्रथमविभक्त्यां सन्ति चेत् अर्थः तु नास्ति इति अहं चिन्तयामि अस्तु एतदपि अहं दृष्ट्वा वदामि परन्तु निश्चयेन द्वितीयस्य भागस्य सति सप्तम्याः प्रयोगः अस्ति वायुः गतवान् यथा हेमा महोदया उक्तवती भार्या बिभ्यति even the wife fears the body iti the corpse उत्तमम् अस्तु इतोपि किम् अस्ति इतोपि वयसि गते अस्तु एकनिमिषम् इतोपि एकः अस्ति अहं वयसि गते परन्तु इतोपि एकः आसीत् that वयसि गते that one I think आम् आम् वयसि गते तत् सम्यक् एव तदपि वयं पश्यामः अस्तु अहम् अग्रिमे वर्गे एतद् वदामि इतोपि उदाहरणानि अत्र भजगोविन्दे अपि सतिसप्तम्याः प्रयोगाः सन्ति अहं वक्ष्यामि अग्रिमे वर्गे इदानीं समापयामः यतः समयः जातः तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अहं मङ्गलश्लोकं वदामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ अस्तु सर्वेभ्यो धन्यवादाः शुभदिनं धन्यवादाः धन्यवादाः महोदय धन्यवादः महोदय अस्तु धन्यवादाः हैवल् महोदय भवान् शिक्षा परीक्षा इति लिखितवान् वा न अहं शिक्षा परीक्षां न लिखितवान् भवद्भिः सह एव अस्तु भवान् परिचय परीक्षां लिखितवान् अत्र आम् अस्तु महोदय परिचयाः किञ्चित्
ओल्ड् क्वेश्चन् पेपर्स् अहं दृष्टवती परन्तु नूतन कोऽपि नास्ति वा? अहं श्रुतवती परीक्षायाः प्रश्नाः किञ्चित् USA मध्ये किञ्चित् भेदः अस्ति परन्तु अहं तमिळुनाडु मध्ये न जानामि अस्ति वा न वा। न वयं तु कोयम्बतूर् केन्द्रस्य परीक्षाम् एव लिखामः। सा परीक्षा तु सुलभा एव अस्ति। तत्र इतोपि पठितुम् अंशाः न सन्ति। पुस्तके ये पाठाः सन्ति ते पर्याप्ताः। तस्मात् अधिकाः किमपि नास्ति। I think this was what was discussed in that meeting last week. They seem to had something meeting, no? They sent us a link. I also didn't go. To the attend that meeting. Last week. महोदय बहवः विषयाः सन्ति, सङ्ग्रहविषयात् अपि च ट्रेडिशन् किमपि अस्ति, शमी शमयते इति सर्वे एतत् सर्वे कण्ठस्थीकरणं करणीयं वा? किं शमी किम् अस्ति अहं न जानामि। कण्ठस्थीकरणस्य आवश्यकता नास्ति। अस्तु, कण्ठस्थीकरणस्य आवश्यकता नास्ति परन्तु अर्थं ज्ञातव्यम्। आम्, स्थूलतया ज्ञातव्यः अंशाः, सर्वे अंशाः स्थूलतया ज्ञातव्याः। ब्राड्ली वी नीड् टु नो, वी डोंट नीड टु मेमोराइज। आङ्ग्लभाषायां लिखितुं शक्यते unless specified. सत्यम्। Unless specified, you know, where they ask for Sanskrit. मातृभाषायां लिखितुं शक्नोति। आङ्ग्लभाषायां हिन्दी केन्द्रम् अवलम्ब्य इदानीं कोयम्बतूर् केन्द्रे हिन्दी भाषायां लिखामः चेत् ते परिशीलनं कुर्वन्ति वा इति न जानामि, परन्तु आम्, यदि वयं in that examination form we have to mention what language, so we have to stick to that language. If you write English there, we have to write in English. When is the exam will be? July end. kada bhavishyati pariksha? अहं सम्यक् July end iti August मासे भविष्यति इति अहं चिन्तयामि। July last Sunday iti न इदानीं भवती हेमा महोदय भवती US केन्द्रस्य विषये वदति वा अथवा अस्माकं कोयम्बतूर् केन्द्रे? what we have to write, only that. आम्, तर्हि अखिला महोदयायाः सम्पर्कं करोतु, सा एव एतत् सज्जीकरोति। I think she only told me it is end of July because I was planning to travel to India, so I had asked her, but now my travel plan is in suspense, so I don't know what I'm going to do. Okay, thank you. Thank you. प्रिया महोदय, भवत्याः कोऽपि प्रश्नाः सन्ति वा? नास्ति महोदय, बहवः विषयाः सन्ति, किञ्चित् क्लेशः भवति, एकमासं पर्यन्तं नास्ति अहं चिन्तयामि, परन्तु अस्तु महोदय। आम्, परन्तु केचनान् विषयान् कण्ठस्थी कृत्वा एव लेखितुं शक्नुमः। इदानीं वाट् आर् द इदानीं 5 types of किमपि तथा सन्ति, तत् सर्वं कण्ठस्थीकरणीयम् एव, अथवा वयं कथं स्मर्तुं शक्नुमः इति न जानामि। अपि च कथायाः सर्वे प्रश्नाः कण्ठस्थीकम् एव करणीयम्। अस्तु महोदय, बहवः सन्ति। अन्यक्रमस्य किञ्चित् अभ्यासं करणीयम्। अन्यक्रमम् इत्युक्ते किं महोदय? पदविभागः, तत्र किमपि श्लोकं अस्तु, आम्, रामायणस्य वा महाभारतस्य वा श्लोकं, भगवद्गीतायाः श्लोकम् अस्ति चेत् तस्य
अन्वयं करणीयम् अस्तु पदच्छेदः अन्यक्रमः इति तत्र कण्ठस्थी किञ्चित् कण्ठस्थीकरणं करणीयमिति अहं चिन्तयामि अस्तु अस्तु महोदय परन्तु भवत्याः कृते सरलमेव भविष्यति चिन्ता मास्तु चिन्ता एव महोदय न न न भवती प्रवेशपरीक्षामपि बहु सम्यक् लिखितवती तथा एव भवति चिन्ता मास्तु अस्तु अस्तु महोदय धन्यवादः अस्तु तर्हि वयं समापयामः अत्र सर्वेषां आम् अग्रिमे सप्ताहे मिलामः धन्यवादः